नारायणीयं 42வது दशकं शकटासुरवधम्। कदापि जन्मर्षदिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुरा महानसस्त्वां सविधे निधाय सा महानसादौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालकप्रभीति सङ्क्रन्दनसङ्कुलारवैः विमिश्रमस्राविभवत् समीपतः परिस्फुटद्धारुचटच्छटारवः तदस्तदा कर्णनसम्भ्रमश्रमप्रकम्पी वक्षोजभरव्रजाङ्गनाः भवन्तमन्तर्ददृशुः समन्ततो विनिष्पतद्दारुणदारुमध्यगम् शिशोरहो किं किमभूदिधृतं प्रदाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलार्द्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयो विसङ्कटं यच्छकटं विपाटितं न कारणं किश्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्वदीक्षकाः कुमारकस्यास पयोदरार्दिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगाद् इति स ते पालकबालका जगुः भिया तदा किञ्चित् जानतामिदं कुमारकाणाम् अतिदुर्घटं वचः भवत्प्रभावा विदुरैरितीरितं मनागिवासङ्ख्यत दृष्टपूतनैः प्रवालताम्रं किमिदं पदं शतं सरोजरम्यौनुकरौ विरोजितौ इति प्रसर्पत्करुणातरङ्गितः स्वदङ्गमापस्पृशरङ्गनाजनाः अये सुतं देहि जगत्पते कृपा तरङ्गपातात् परिपातमद्य इति स्म संगृह्य पिता त्वदङ्गकं मुहुर्मुहुः श्लिक्ष्यति जातकण्टकः अनोनिलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवं प्रभूजितैस्तत्र ततो द्विजादिभिः विशेषतो लम्बितमङ्गलाशिषः व्रजं निजै बाल्यरसै विमोहयन् मरुत्पुरादि सरुजां जहीहि मे। गुरुवायूरप्पा चरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।